वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ఓం నమో భగవత్యై వాత్సల్యస్వరూపిణ్యై నమో నమః. శుభోదయం. చక్కని శ్రీ క్రోధీనామ సంవత్సరం, ఉత్తరాయణం, వసంత ఋతువు, వైశాఖమాసం, కృష్ణపక్షంలో ద్వితీయ తిథి పూర్వకంగా సాగుతున్నటువంటి చక్కని అందమైనటువంటి శనివారం నాడు ఈ విధియా తిథి పూర్వకంగా ఆనందాన్ని సమస్తమైనటువంటి భక్తులకు అనుగ్రహిస్తున్నటువంటి మాతృమూర్తి, వాత్సల్యమూర్తి, మంత్రమూర్తి అయినటువంటి పద్మావతీదేవి అదిగో స్వర్ణ సింహాసనం మీద చక్కగా అందమైన విశాలమైన తామరరేకుల వంటి కన్నులతో ఆశీర్వదించి అనుగ్రహిస్తున్నారు తమ నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని. పద్మపత్రేక్షణాయై చ పద్మాస్యాయై నమో నమః. అదిగో చక్కని వేదము జాతవేద పవిత్రపత్ పవిత్రేణ పునాహిమా శుక్రేణ దేవతీజ్యత్ అగ్నే కృత్వా క్రతుం మృణో యత్తే పవిత్రమక్షసి అగ్నే విడతమంతరా బ్రహ్మతేన పనీమహే ఉభాభ్యాం దేవసవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యైవ క్వే స్తనవో వీతపృష్ఠాః త్వయామటन्तస్య సమాజ్యేషు వయజ్ఞస్యామపతయోరగీణాం వైశ్వానరో హత్యభిర్మా పునాతో వాతప్రాణేనే శిరోమయో భూః ద్యావా పృథివీపి కసాపయోభిः कृतावरी यज्ञिजे मा पुनीतां मृगद्भिः सविदत्भिः परिषिष्ठेत्तेव मन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानेरध्येति इडिभिः संहृतकमरसं सर्वकमसपूतमस्नाति पतितं मातिरिस्वना पावमानीर्य अध्येति इडिभिः संहृतकमरसं तत्मेतरत्परीरुहे क्षीरकमसर्पिर्मधोदकं पावमाने स्वस्तिगनीः सुदुघाह्यपगस्वतीः इडिभिः संहृतो रसः ब्राह्मणेषु मृदकोहितं पावमानेत्यसन्तुनः इमं लोकपथो अमुं कामान् समर्थयन्तु नः देवे देवे समाभृताः पावमाने प्रत्यगनीः ऋतुखाकिकृतच्युतः ऋडभिः संभृतो रसः ब्राह्मणेषु मृदकोहितं येन देवा पवित्रेण आत्मानं पुनदे सदा तेन साहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं ततोऽद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सह मा पुनातु सोमस्वस्यावरुणः समीच्या यमो राजा प्रमणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतगे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्त्वत्पिपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः
भावे सत्रमासता सिद्धिपरिमितङ्गसस्कामाः ते ब्रुवन् यन्न प्रथमङ्गसदिच्छात् सर्वेषां न तत्सहासदिति तेषां कुरुक्षेत्रं वेदिरासीत् तस्यैखाण्डवो दक्षिणार्ध आसीत् तूर्ध्वमुत्तरार्धः परिणज्यखनार्धः मानवोत्करः तेषां मखं वैष्णवंस आच्छत् अन्यकामगता तेनावाहक्रामत् तन्देवा अन्वाजन् यशो वरुरुत्समानाः तस्यान्वागतस्य प्रवजाद्धनुरजागता दक्षिणादिशवः तस्मादुषसन्वं पुण्यजन्मा यज्ञजन्मा हि समेककुसन्तं बहवो नार्थदुष्टवन् तस्मादेकमिषु संविनौ बहवो निर्दिष्टानाभिषिक्तवन्ति सोऽस्मयता एकं मासन्तं बहवो नाभ्यधरिषि सुरुषि सत्यदुष्मजानस्य तेजोबाहक्रामत् तद्देव ओटधीषण्यमृजुः ते श्यामाका अभवन् प्रजाका वीनामहिते तत्प्रजाका नागत्प्रजागत्वां तस्मात्तीक्षतेनाभिरिक्यस्मेतुजामुः चेतुदोधृत्यैः तदनप्रतिष्ठभ्यादिष्टते सा उपदेकाः पुवन्वरं प्रणामहे अथवा यमगौरं भजामा यत्तजगनामा ततपोषितृणतामेति तस्मादुपदेका यत्तजगनन्ति ततपोषितृणन्ति पादेव तस्यासां तस्यामप्यादन् तस्यसनविश्वमानकोशिरमुदवर्तयते तस्यावाप्तिः अनुप्रावर्तता यत्प्रावर्तता तत्र वक्यश्चक्रवस्यत्वां यत्रा तद्धर्मस्य घर्मत्तां महतो वेद्यमपप्यति तन्महावीरस्य महावीरत्वां तस्यास्तमफलन् तत्सम्राज्यसम्राट्तां नक्षत्रतं देवताः श्रेयसात्मकिन्नता अग्निप्राणसमनौ इन्द्रोमात्यन्तरकोसमनौ विश्वे देवात्मदेकसमनौ तेनापतीर्णागत्येन गजमानाः नाशिशोभारुन्धता वसुवर्कल्लोकमभ्यजगन् ते देवा अश्विनाब्रुवन् विरजो वैत्सः इदं यज्ञश्चतुरप्रतिशतमिति तावप्रोतां वरं वृणावहै सह एव नावत्ताभिगृह्यतामिति ताभ्यामेतमाश्विनवगृह्णन् तावेतद्यज्ञश्चतुरप्रत्यसत्तां यत्प्रवर्ग्यः तेन दतीष्णागत्येन गजमानाः अवाशिशोरुन्धता अभिजुवर्कल्लोकमजगन् यत्प्रवर्ग्यं प्रवणक्ति यज्ञस्यैवतच्चिरप्रतिदधाति तेन दतीष्णागत्येन गजमानः अवाजिरोरुन्धे अभिजुवर्कल्लोकं जगति तस्मादेष आश्विनप्रवजाजिवा यत्प्रवर्ग्यः स्वावित्तं जुहोति प्रसूहति चतुर्गृहीतेन जुहोति चतुष्पादप्रसवः प्रसूनेवावरुन्धे ततस्फोटितः विश्वेव प्रतिष्ठति चन्दाकं देवेभ्योपाक्रामन् नवभागानि हव्यं वक्ष्यामि किति चतुर्गृहीतमधारयन् पुरोगवाक्याजी याज्याजी देवताजीव हत्काराय यच्चतुर्गृहीतं जुहोति चन्दाकस्य विडस्पीनाति तान्यस्य पीतानि देवेभ्यो हव्यं वहन्ति सम्भवाजिनो वहन्ति ओदव्यं दीक्षितस्य गृहा हिनाहोतौया इति अविर्वेदेज्यतः इत्युहुयात् अविष्वङ्गिजमानमग्नो प्रदुध्यात् यन्न जुहुयात् यज्ञपरुरन्तर्यात् यजुदेव पतेत् यः विष्कतङ्गिजमानमग्नो प्रदधाति न यज्ञपरुरन्तरेति कागत्येनं दाकसत्यमन्यता तस्यैव हर्कारो अभ्युज्यते अर्चनते तस्यैर्द्वेषानसप्परापदते पृथिवीमध्वप्रापिषते यशोनिष्ठः यत्पृथिवीं प्रापिषते सखादेरो भवते स्वप्रसूने स्वोजां यच्चाजज्ञस्थिर्भवति कुन्दसामे अवरसेन गच्छत्यतिरसंभरति यदोदुम्बरी ऊर्ध्वा उदुम्बरः ऊर्ध्यैव गच्छत्यतिरसंभरति यद्वैणवी तेजो वै वेणुः तेजसैव यज्ञस्य शिरसंभरति यद्वैकिङ्कटी
मादत्ते प्रसूति अश्विनो बाहुभ्यां विद्याः अश्विनो हि देवानामध्वर्यो आस्ताम् पूर्णहस्ताभ्यां विद्याः यज्ञैः वज्र इव वा एषा यदभिः अभ्यरसिनादिरसेत्याः शान्तेः अध्वर्गदेवेभ्यगित्याः यज्ञो वा अध्वरः यज्ञकर्देवेभ्यगति वा वेदताः उत्तिष्ठ ब्रह्मणस्पतिरित्याः ब्रह्मणेव यज्ञस्य शिरोच्छैति वेदब्रह्मणस्पतिरित्याह प्रत्यैव यज्ञस्य शिरोच्छैति तदेव्येतु संहृतेत्याह यज्ञोऽपि संहृताः अच्छावीरन्नद्यं मङ्गिराडतमित्याह पान्तो हि यज्ञः देवागच्छन्नगन्तनगित्य देवायज्ञन्नगन्तो नगित्याह देवानेव गच्छनयः कुरुते देवी इत्या वा पृथिवी अनुमेव कुंसा सामित्याह आभ्यामेवानुमतो गच्छस्य आभ्यामेवानुमतो गच्छति शिरः संभरति सिद्ध्यासमत्यमखच्यतिरगित्याः यज्ञो वै मखः सिद्ध्यासमत्य यज्ञस्य शिरगिति वा वेदताः मखागत्वा मखत्यत्वासीर्तगित्याः नृत्यस्येवे निर्तरति श्रीहरति जग इमे लोकाः येभ्य केवलोकेभ्यो गच्छत्य शिरः संभरति तूष्टेन्द्रदर्थकं हरति अपरिमितादेव गच्छत्य शिरः संभरति वत्खनादग्रे हरति तस्मान् वत्खनकरुण्यतमः यच्चक्र आसीदित्याह अस्यामेवानुमतो गच्छत्य शिरः संभरति ऊर्जुं वा एतकोरसं पृथिव्या उपदीका उद्दिहन्ति यद्वल्मीकमपासंहारो भवति ऊर्जमेव रसं पृथिव्या अवरुन्धे अथो श्रोत्रमेव श्रोत्रकृत्येतत्पृथिव्याः यद्वल्मीकः अपधीरो भवति यदेवं वेद इन्द्रो वृत्ताय वज्रमुदगच्छते सगत्र गत्र पराक्रमता तन्नाधिकता तवोदेकत्वं वे पराक्रमता सोऽधिकता सोऽब्रवीत् ऊतिं वै मेधागति तदोदेका रामोदेकत्वं यदोदेका भवन्ति यज्ञायैवोतिं दधति अग्निजा असि प्रजापतेरेदगित्याः ये वरदः पशून् पाविटते तमेवावरुन्धे पञ्चैते तुम्भारा भवन्ति पाङ्क्तो यज्ञः यावायमेव यज्ञः तस्य शिरः संभरति अग्नये प्रावसुमते स्वाहेत्याः सौवा आदित्यो हक्तिर्वसुमान् तस्मादेवैर्जुहोति सोमागत्वा रुद्रवते स्वाहेत्याह चन्द्रमा वै सोमो रुद्रवान् तस्मादेवैर्जुहोति वरुणागत्वा रुद्रवते तमेवावृन्धे पञ्चैते सम्भारा भवन्ति पाङ्क्तो यज्ञः यावानेव यज्ञः तस्य शिरः संभरति यत्राम्याणाहं वसूनां जन्मना संभरेत् ग्राम्यान् वसून् शुचार्पयेत् कृष्णाजनेन संभरति आरण्यानेव वसून् शुचार्पयति तस्मात् समावत् पशूनां प्रजायमानानाम् आरण्याः पशवक्नीजांसः शुचाकृताः वामनः संभरति अतो अक्षस्य मेध्यं परिगृह्यागन्ति दक्षतामवहन्ति बहवो हरन्ति अपठितमेवास्मिन् दधति उद्धते सुगतोपोक्ते परिश्यते निर्दधति शान्तिः मदन्त्रीभिरुपसृजति चेदगेवास्मिन् दधाति मधुत्वा मधुलाकरोत्पित्याः ब्रह्मणैवास्मिन् तेजो दधाति यत्राम्याणां पात्राणां कपालेः सकं सृजेत् राम्याणि पात्राणि शुचार्पकेत् कर्मकपालेः सकं सृजति एतानि वा अनुपजीवनीतानि तान्यविचार्पकति तत्कदाभिः सकं सृजति धृत्यैः अथो सम्प्राजाम् अदलोमेः सकं सृजति एषा वा अग्ने प्रजातनोः यदजा ते जैवेनन्दनवा सकं सृजति अथो तेजसा
कृष्णाजनस्य लोमभिस्सकं सृजति यज्ञोऽपि कृष्णाजनौ यज्ञेनैव यज्ञकं सृजति परिश्रुते करोति ब्रह्मवट्टस्य परिगृहेते न कुर्वन्नभिप्राण्यात् यत्कुर्वन्नभिप्राण्यात् प्राणान् शुचात्मजेत् अपहाय प्राणति प्राणानाङ्गोऽपीठाय न प्रवर्त्यञ्चान्तरे जात् तदन्तरे जात् दुष्कर्मा स्यात् तस्मान्नान्तरायम् आत्मनो गोपीठाय वेणुना करोति तेजो वै वेणुः तेजप्रवर्त्यः तेन देवदेन समर्थयति मखस्य शिरोऽसीत्याह यज्ञो वै मखः तस्यैतच्छिरः यत्प्रवर्त्यः तस्मादेव वाह यज्ञस्य पदे स्थगित्याह यज्ञस्य केते पदे अथ प्रतिष्ठितीम् स्वागत्रेण स्वाणं ददा करोमीत्याह छन्दोभिरेवेनं करोति त्रेभ्यं करोति जग इमे लोकाः येषां लोकानामाप्तैः छन्दोभिः करोति वेद्यं वै छन्दागुंसि वेद्येनैवेनं करोति वेद्येनैवेनं करोति यजुराभिलं करोति प्रजावृत्ते यन्तं करोति प्रजापतिना यज्ञमखेन संहितां यन्तं करोति यज्ञपुरुषा संहितां यन्तं करोति एतावत्ते पुरुषे वीर्यं वेद्यसंहितम् अपरिमितं करोति अपरिमितस्यावरुद्धे परिग्रीवं करोति धृत्यैः सूर्यस्य हरसाश्चाजेत्याह यथा गजुरे वैतत् अत्वसखेन धूपयति राजावत्यो वा स्वस्य योनित्वाजा कृष्णा अत्वच्चनिष्पटसीत्याह असौ वा आदित्यो वृषा स्वः सत्यसन्दाकं च निष्पते छन्दोभिरेवेनं धूपयति अच्युषे यत्साधोतिरे स्पेत्याह वेदके वात्किं दधाति वारुणो विद्धः मैत्रियो वैदिशान्तैः सिद्ध्यै त्वेत्याह यथा यज्ञोरे वैतते देवस्पादविदोत्वपत्त्याह उदप्रसोदकेवेन ब्रह्मणा देवताभिरुत्वपति अपद्यमानपृथिव्यामासाटित आपृणेत्याह तस्मादग्निस्सर्वाणिसोर्विभाति उत्तिष्ठप्रकण्भवोऽर्थत्तिष्ठध्रुवत्वमित्याह प्रतिष्ठित्यै ईश्वरो वा एषोऽन्धो भवितोः यत्प्रवर्त्यमन्वीक्षते सोऽत्यच्युत्वात्कृषान्वीक्षकित्याह कक्षशोकोऽपीठाय सजवेत्या साधवेत्या दुःखित्वा भूत्यैत्वेत्याह इयं वार्जुः अन्तरिक्षकं साधु असौ सुक्षितिः यशो भूतिः समाने वास्मि लोकान् कल्पयति अथो प्रतिष्ठित्यै वेदामाहाममो मा विश्यागणौ विशापतुभिर्ब्रह्मवत्यतेन पर्यूहामीत्याह विषैवेनं पदभिर्ब्रह्मवत्यतेन पर्योहति विषेदराजन्यस्य ब्रूजात् विषैवेनं पर्योहति पाशोभेदेति वैश्यस्य पशुभिरेवेनं पर्योहति असत्यं वात्कमना आच्छृण्णाम् आच्छृणत्ति देवत्यागः अदक्षीरेणाच्छृणत्ति परमं वा एतत्पयः एतदक्षीरं परमेणैवेनं भगसाच्छृणत्ति यदुषा व्यावृत्ति छन्दोभिराच्छृणत्ति छन्दोभिर्वा एष क्रियते छन्दोभिरेव छन्दाकस्याच्छृणत्ति सन्धिवाचमित्याह वाचमेवावरुन्धे शृन्ध्योर्जमित्याह ऊर्जमेवावरुन्धे शृन्धिहावीरित्याह हविरेवागः देवपुरत्रदध्यासन्त्वेत्याह यथा गजुरे वीरते ब्रह्मन् बदरिष्यामहोदर्घर्ममभिष्टिहीत्याह एष वा एतदिह बृहस्पतिः यद्ब्रह्मा तस्मादेव प्रतिप्रोच्य प्रचरति आत्मनो नाहत्यै यमागत्वा मखागत्येत्याह एता वा एतस्य देवता आह ताभिरेवेन गो समर्थयति पठन्तेभिः प्रोक्षति एत एवास्मिन् दधाति अभिपूर्वं प्रोक्षति अभिपूर्वमेवास्मिन् तेजो दधाति य प्रोक्षति प्रियावृद्धिज्ञः अथो मे छत्काय होतान्वाः रक्षतामपहत्यै
अनुमानौ प्राणानागो सम्पत्ति चुक्तभस्वते चागत्ते दिवान्वाः रागत्रो हि प्राणः प्राणमेव यजमाने दधाति सन्ततमन्वाः प्राणानामन्नात्यक्तसन्दत्ते अथो रक्षतामपहत्ते यत्परिमिता अनुप्रोजात् परिमितमवरुन्धेत अपरिमिता अन्वाः अपरिमितस्यावरुद्धे शिरो वा एतद्यज्ञस्य यत्प्रवर्त्यः कूर्मुञ्जा आह तन्मयेन्द्रो वेदो भवति कूर्त्यैव गच्छसुरः समर्थयति प्राणाहुतेर्जुहोति प्राणानेव यजमाने दधाति सप्तजुहोति सप्तवीशीर्षण्या अप्राणाः प्राणानेवात्तिं दधाति देवस्तादवितामध्वानकृत्याः चेतसैवेन मनस्ति पृथिवीन्दमनस्ताकस्वेरिहिरण्यमुपा अस्ति अस्यार्णदिताः जा शिरो वा एतद्यज्ञस्य यत्प्रवर्त्यः अग्निः सर्वा देवता आह प्रणवानादीप्योपा अस्ति देवता स्वेव गच्छस्य शिरा प्रतिदधाति अपरिशीर्णाग्रं भवति एतत्परिशिक्येषः अर्चिरसि सोजरसीत्याह तेज एवात्मन् ब्रह्मवट्टसन्दधाति सगुणेतस्त्वमहागो असीत्याह महानिक्येषः ब्रह्मवादिनो वसन्ति एते वावदृत्विजः एतदसपूर्णमासयोः अथ कथा होता यजमानाजाशिषा यजमानाजाशिषो नासा अस्तगिति पुरस्तादासे खलु वा अन्यो यज्ञः उपरिष्टादासीरण्यः अनासृत्या पुरस्तादिगते तानि गजोगस्याः शीर्षदगे विगज्ञस्य यजमान आजिरो वरुन्धे आयुपुरस्तादाः प्रजान् दक्षिणतः प्राणं पश्चात् श्रोत्रमुत्तरतः गृहजिमुपरिष्टात् प्राणानेवात्मि समीचो दधाति ईश्वरो वा एतदिशो नोन्मदितोः यन्दिशानुजा स्थापयन्ति मनोरस्वासि भूरिपुत्रेति मामभिमिषति इयं वै मनोरस्वा भूरिपुत्रा अस्यामेव प्रतिष्ठत्यनुन्मादाजा सोपतदा मे भोजा मामा हिगुंसेत्याह हिगुंसाजि यतस्थापरेचितगित्याह अपटितिमेवात्मं दधाति शिरो वा एतद्यज्ञस्य यत्प्रवर्त्यः असौ खलु वा आदित्यप्रवर्त्यः तस्य मरुतोरस्पयः स्वाहा मरुद्भिः परिष्यगस्वेत्याह ममेवादित्यगौरत्वभिः पर्योहति तस्मादसा वादित्यो विष्णुल्लोके रत्वभिः पर्योदः तस्मात् राजा विशापर्योढः तस्मात् ब्राह्मणे सुजाते पर्योढः अग्ने सृष्टस्व गतः विकङ्गतम्भा अच्छते एतैकङ्गताः परिसयो भवन्ति भा एवावरुन्धे द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे अस्ति त्रयोदशो मासगित्याहो त्रयोदशपरिधिर्भवति तेनैव त्रयोदशं मासमवरुन्धे अन्तरिक्षस्यान्तर्भिरसीत्याहव्यावृत्ति देवं तमतस्तागस्वेच्चुपरिष्टाद्धिरण्यामाधि यदधाति अमुष्या अनदिताहाया अथो आभ्यावेन भगतः परिगृह्णाति समास्त्वाग्नऋतो वृद्धयन्तु संवत्सरार्षयोजाने सत्या सन्दिव्येन देदेहिरोचनेन विश्वाभाहि प्रतिशतदस्रः संसेदस्वाग्ने प्रजाबोधयैरमुच्चदिष्टमहते सौभागाय दे अग्ने ब्रह्माणस्ते सन्तमान्ये तामग्ने वनदे ब्राह्मणाग्ने शिवो अग्ने संवराने भवानः जाह्यप्रायच्छन्न एवाग्नेधारयारयं मात्वानक्रन्वोर्वजदोऽनकारिणाः तत्रमग्ने संयमामततुभ्यापसत्तावर्धतान्ते अनक्षतः तत्रेणाग्ने सायस्सग्धराविश्वमित्रेण
सजातानां मध्यमस्ताय धीराज्ञामग्नाविहव्यो अदिदिः अदनिः अधश्रद्धा जजत्यमञ्जरादिमग्ने विश्वाक्यज्ञातुरितातगस्वातात्वं भग्गसगवेरग्गरयन्दाः अनादृश्यो जातवेदानक्षतो विरालज्ञाक्षत्रवृद्धेदिः विश्वासा प्रपञ्चन्मानोषैर्भयशिवाभिरद्यपरे पाहिनो वृजे बृहस्पते तविदर्भोदयेनाङ्गसग्गते तं गच्छन्तराङ्गसग्गतेषाधि वर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः नमत्र भूयादजज्जमस्य बृहस्पते अभिदत्ते रमञ्जः प्रत्योगतामच्युनामत्यमत्माद्देवानामग्ने विषजातसेभिः उद्भजं तमातत्परिस्तपश्यन्त उत्तरम् एवं देवत्रा सूर्यमघन्मज्जतिरुत्तमाम् समिद्धो अञ्जन्कतारं मतेनाङ्गतमग्ने मधुमत्पिन्वामानः आजीवहन् वाजनं जातवेदो देवानां वक्षे प्रयमाददस्तम् देवान् अनत्वा सप्ते प्रतितः सचन्दाङ्गस्वधामस्मै यजामानाय देहि दत्ताजवन्दत्तवाजन्नादत्तासमेदत्तदप्ते अग्नेत्वा देवैर्वदभित्तजोषा प्रीतं वन्यं वहतु जातवेदाः तीर्णम्बरे सुष्ठरे माजुषानोर्वतप्रदामानं पृथिव्यां देवेभिर्युत्तमते तजोषास्योनं कृण्वानासो वितेदधतु एतावो वस्सुभगा विश्वरोपाविपक्ष विश्वयामाना उदातैः विश्वासते कवडशुम्भामानान्द्वारो देवेश्वप्रायणा भवन्तु अन्तरामित्रावरुणाचरन्ते मुखं यज्ञानामभिधं विधाने सदावाग्यजगरण्यसोजल्पेरदत्सयोनाजगता आदयामि प्रथमा वाग्यदरधिरादवर्णा देवो वच्यन्तौ भुवानान् विश्वा अभिप्रयं सोदाना वाम्यमाना ओताराज्योतिप्रतिदादिसन्ता आदित्यैर्नो भारते वष्टयज्ञरस्वते रुद्रैर्नावेद विलोप उतावसभित्तजोषा यज्ञन्नो देवैरमतेर्दत्ता तुष्टा वीरं देवकामं जजानत्तोट्टमभाजायताजुरज्वाः तोट्टेदं विद्वं भवानं जजानभः कर्तारामः यक्षहोतः अश्वोगतेनत्मन्नाथमक्त उपादेवारुतथपादयेतो अनत्पदर्देवलोकं प्राजानन्नग्निना हव्यास्वादितानि वक्षते प्रजापतेस्तपदवृधरः सद्यो जातो दादृशे यज्ञमग्ने स्वाहागतेन अभिषा पुरोगाजायिराद्य अभिरातन्तु देवाः नमस्ते रुद्रमण्यपावतो तैषावे नमः बाहुभ्यामुदते नमः ध्याते रुद्रशिवातनो रघोरापापगासिनि तया नस्तन्वा सन्तामजागरे सन्तापि च आकशीः आमिषं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गे रत्रताङ्कोरुमाहिज्ञसे पुरुषं जगात् शिवेन वदधात्वा गिरिसाच्छावदामसि यथा नः सर्वमिञ्जहात यक्ष्मङ्गसुमना असत् अध्यावोतदेवत्ता प्रथमो दैव्योऽभिषगे अहेगतसर्वाञ्जं भजन् सर्वाश्च यातु धान्योदराचि परासुवा असव्यस्ताम्रो अरुणवतबभ्रस्व मङ्गलाः हे चेनङ्गरुद्राभितो दिक्षुश्रुतात्सागस्रथो वेशागेलायेमहे असव्योमसर्पातनीलग्रीवो विलोहितः तैनं गोपादिशन्नदिशन्नुतहार्यसदृष्टो मेलयातनः नमोऽस्तनीलग्रीवाय सहस्राक्षाय मेलुषे
अतो येत्तसत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्चधन्वानस्तमभयो रात्रिनोज्या याश्च तेस्तैषा वपरता भागवो वप विद्यन्दनं कपर्दिनो विशल्यो भानाभावुत अनेधन्नत्तया इषा व आभुरस्य निषङ्गतिः परिते धन्वानो हेतिरस्मां व्रेणक्तविश्वताः अतो येषु दिस्तवारे त्वन्निदेहितं याते हेतर्मे लट्टमहस्ते बभूव देदनोः तयास्मान् विश्वतस्तमा यक्ष्मजा परे भुज अपदत्तधनट्वङ्गसकस्राक्षसते एषुजे शीर्यशल्याणां शिवो नः सुमना भव नमस्तायोधायानादताय दृष्णवे भाव्यामुदते नमो बाहुभ्यां तव धन्वाने मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानावुक्षितं मानो वधे पितरं मोदमातरं प्रयामानस्तन्वो रुद्धरेरुडः मानस्तोकेतनाय मानायोषिमानो गोषुमानो अश्वे सुरेरुडः मानो वीरान् रुद्रभामिनो वधेर्हविष्मन्तसदमित्वा अवामहे नमो हिरण्यभागवेशयनान्यदधान् सपदाय नमो नमः वृक्षेभ्यो हरे केशेभ्यः पशूनां पदाय नमः नमः षष्पिञ्जराय पुषेमते पतीनां पदाय नमो नमो हरे केदायोपवीतिनां पदाय नमः नमो बभ्रुषायां व्याधिनां पताये नमो नमो भवस्याहेत्ते जगतां पताये नमः नमो रुद्राय आददाय नक्षत्राणां पताये नमो नमः सूदायाहन्ते वनानां पताये नमः नमो रोहिताय स्तपताय वृक्षाणां पताये नमो नमो भवन्तय वारिवस्कताय औषधीनां पताये नमः नमो मन्त्रिण वानजाय कक्षाणां पताये नमो नमः उच्छैर्घोराजाक्रन्दयते पत्तीनां पताये नमः नमः कृष्णाय धवते सत्त्वानां पताये नमो नमः सहमानाय व्याधिनेनां पताये नमः नमः ककुभाय निषङ्गनास्तेनानां पताये नमो नमो निचरवे परिचरायारण्यानां पताये नमः नमो वञ्चते परिवञ्चते स्थायूनां पदाये नमो ఓం నమో భగవత్యై పద్మాసనాయై నమో నమః. అదిగో మాతృమూర్తి పద్మావతీదేవి చక్కగా తమ స్వర్ణ సింహాసనం మీద పద్మాసనస్థయై అత్యంత ప్రకాశవంతమైనటువంటి తమ యొక్క చిరునవ్వులతో విశ్వాన్ని ఆశీర్వదిస్తూ ఉండగా అద్భుతమైన అత్యంత పరిమళభరితమైనటువంటి మల్లెల పుష్పహార బంధంతో ఒకరి హృదయాన్ని మరొకరు చక్కగా స్పృశించుకుంటూ అటు అమ్మవారు ఇటు అయ్యవారు ఇరువురు కూడా లక్ష్మీనారాయణ పూజాత్మకమైనటువంటి వధూవర పూజా విశేషాన్ని పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి కైంకర్య పనులు నిర్వహిస్తూ ఉండగా స్వీకరిస్తూ ఉన్నారు. సర్వసంపత్స్వరూపిణ్యై సర్వారాధ్యై నమో నమః హరిభక్తి ప్రదాత్యై చ హర్షదాత్ర్యై నమో నమః. ధన్వాజభ్యశ్చవో నమః నమః ధన్వానేభ్యప్రతితధానేభ్యశ్చవో నమో నమః ఆజత్సద్భ్యోస్సద్భ్యశ్చవో నమః నమో విసద్భ్యో విద్యద్భ్యశ్చవో నమో నమః సపద్భ్యో జాగ్రద్భ్యశ్చవో నమః నమః శయానేభ్య ఆసీనేభ్యశ్చవో నమో నమః తిష్టద్భ్యో దావద్భ్యశ్చవో నమః నమః సభాభ్యః నమో నమో శ్వేభ్యో శ్వాపతిభ్యశ్చవో నమః నమః వ్యాధినేభ్యో విద్యంతేభ్యశ్చవో నమో నమః ఉగానాం భద్రగ్రహతేభ్యశ్చవో నమః నమో గణేభ్యో గణపతిభ్యశ్చవో నమో నమో వ్రాతేభ్యో వ్రాతపతిభ్యశ్చవో నమః నమో రుచ్చేభ్యో రుచ్ఛపతిభ్యశ్చవో నమో నమో విరూపేభ్యో విశ్వరూపేభ్యశ్చవో నమః నమః శ్రీరాంభ్యశ్రీరాణంభ్యశ్చవో నమో నమో రథేభ్యో రథేభ్యశ్చవో నమః
नमक्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगजभ्यश्च वो नमः नमः शुभ्यः शुभादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपताय च नमो नीलग्रीवासितिकण्ठाय नमः कपर्दिनाय च वित्तकेताय च नमः सहस्राक्षाय च ततधन्वने च नमो गिरिसजाय च प्रविष्टाय च नमो मेलुट्टमाय च शोमते च नमो रस्वाय च वामनाय च नमो प्रगते च वर्षीयते च नमो वृद्धाय च वृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आसवे च जटाय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो च घन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वधान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरादाय च नमः शूराय च वपेधिनाय च नमो बिल्मिनाय च कवचनाय च नमो वर्मिणाय च वरोधिनाय च नमः श्रुताय च श्रुतसेनाय च नमो दन्तभ्याय च हरण्याय च नमो दृष्टवे च प्रमृषाय च नमो निषङ्गनाय च शुधिमते च नमस्तेष्णेषावे च युधिनाय च नमः स्वायुधाय च सुतन्वानाय च नमः श्रुत्याय च वत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च रस्याय च नमो नादेयाय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो च कन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरादाय च नमः शूराय च वपेधिनाय च नमो बिल्मिनाय च कवचनाय च नमो वर्मिणाय च वरोधिनाय च नमः श्रुताय च श्रुतसेनाय च नमो दन्तभ्याय च हरण्याय च नमो दृष्टवे च प्रमृषाय च नमो निषङ्गनाय च शुधिमते च नमस्तेष्णेषावे च युधिनाय च नमः स्वायुधाय च सुधन्वानाय च नमः श्रुत्याय च पत्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च रस्याय च नमो नादेयाय च वैसन्ताय च नमः कोप्याय च वट्याय च नमः ईध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः सङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनिजते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवे च मजोभवे च नमः शङ्कराय च मजत्कराय च नमः शिवाय च शिवताराय च नमः पार्याय च भार्याय च नमः प्रतरानाय च उत्तरानाय च नमस्तेथ्याय च कौल्याय च नमः षष्ट्याय च पैण्याय च नमः सिगत्याय च प्रभाक्याय च नमः किग्गशिलाय च क्षयनाय च नमः कवर्धनाय च पुलस्तनाय च नमायिरण्याय च प्रबध्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेट्याय च नमो हृद्याय च निवेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुट्याय च हरित्याय च नमः पाग्यसप्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्भुरमानाय च विघ्नते च नमः आख्यितते च प्रख्यितते च नमः षड्गोत्रभ्यश्च वो नमः
नमो वक्रिकेभ्यो देवानाङ्गहृदयेभ्यो नमो विजन्वत्तेभ्यो नमो विक्षणत्तेभ्यो नमो नरहतेभ्यः द्रापे अन्दादत्पदे दरिद्रणीलालोहिता आसां प्रजानामेषां पशूनां मा भेर्मरोन्मोचानकिञ्चनामामते मा रुद्राय तपसे एकवर्धना क्षयद्वे राजप्रपारामहे मतिः यथा समसद्धिपजतिष्पश्वं पुष्ठं ग्रामे अस्मिन्नानातुलं याते रुद्रशिवातनो शिवा विश्वाः भेषजि शिवरथस्य भेषजि दया नो मुलजीवते हरिणो हेते रुद्रस्य वृद्ध्यात्परित्वेणस्य दुर्मतिर्महीगात् अवस्थिरमगवद्वत्तनट्टमेण्वत्तोकायतनायाजमृल मेलट्टमशिवातमशिवो नः सुमना भव रमे वृक्षायुधं नदाय कृत्यं वसानाचारपिनाकं बिभ्रता गाहि के रुद्रविलोयतनमस्ते अस्तु भगवः आस्ते सहस्रज्ञे हेतयोऽन्यमत्तन्निवापन्तु ताः सहस्रानुसहस्रशो भाग्योस्तव हेतयाः तासामीशानो भगवत्पराचीनामुखाकृति असङ्ख्यातसहस्राणि ये रुद्रादिभूम्यां तेषाग्रसहस्रयोजने वदन्वानतन्मति अस्मिन्माहत्यार्णवेन्तरिक्षे भवाधि तेषाग्रसहस्रयोजने वदन्वानतन्मति नीलग्रीवासतिकण्ठादिवग्रुद्रा उपश्रुताः तेषाग्रसहस्रयोजने वदन्वानतन्मति नीलग्रीवासतिकण्ठाः सर्वाधक्षमाचराः तेषाग्रसहस्रयोजने वदन्वानतन्मति ये वृक्षेषु षट्पञ्चारा नीलग्रीवा विलोहिताः तेषाग्रसहस्रयोजने वदन्वानतन्मति ये भूतानामधिपतयो विशिखाशक्कपर्दिनाः तेषाग्रसहस्रयोजने वदन्वानतन्मति येन्नेषु विध्यन्ति पात्रेषु पादोजनान् तेषाग्रसहस्रयोजने वदन्वानतन्मति ययेतावन्तश्च भूजाग्रदत्तदिशो रुद्रावेदस्थिरे तेषाग्रसहस्रयोजने वदन्वानतन्मति येन्नेषु विध्यन्ति पात्रेषु पादोजनान् तेषाग्रसहस्रयोजने वदन्वानतन्मति नमोऽस्तु रुद्रेभ्यो ये दिविजेषां वर्षमिषावः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रदेशेर्दशो देशेर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो मृळयन्तु ते नो वन्तु तेजं दृष्ट्वाश्च नो द्वेडतमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षेषां वादैषावः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रदेशेर्दशो देशेर्दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो मृळयन्तु ते नो वन्तु तेजं दृष्ट्वाश्च नो द्वेडतमेषां दद्मः मन्दस्तनमोऽन्तस्सन्तं दयापां प्रभेणमग्नाधरदस्य मन्ध्ये उत्सं सदधारमर्वन् समुद्रयज्ञहदानमावेशस्व गीतं मे मक्षगतमत्सयोनं कृते सुतगतं वत्सधाम अनश्वधमावागमादयस्य स्वाहा आगतं विदवक्ष्यहव्यं समुद्रादूर्निर्मदो मावुदारदुपार्दशनासमामतत्त्वमानटे यदनामगुप्तं यदच्चेदत्वा देवानामृतज्जनाभिः अयन्नामप्रभ्रवामागतत्यात्मयज्ञदारयामानमोभिः उपब्रह्मात्रेण वच्छस्य मानन्दशृङ्गावमेद्गौरयेतत् सङ्गात्रयोऽस्य पादाद्वेषिषदप्तादोऽस्य त्रिधा बद्धो वृषभोरो रवीति महोदेवो मत्याव आविवेश त्रिधा हितं पनिपरदुःख्यमानङ्गवेदे वासो गतमन्वा विन्दन्न इन्द्र एकङ्गसूर्येकं जानवेनादेकग्रस्वधया निष्ठादक्षुः ॐ नमो भगवत्यै हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः చంద్రశోభాస్వరూపాయై రత్నపద్మే చ శోభనే. అదిగో మాతృమూర్తి పద్మావతీదేవి చక్కగా స్వర్ణ సింహాసనం మీద అన్ని విధాలైన ఆభరణాలతో అద్భుతమైన కళ్యాణ శోభా విధాయకమైనటువంటి అలంకారాలు ఆభరణాలతో ప్రకాశిస్తూ ఒకవైపు సగుణంగా, ఇదిగో స్వామివారి పాదాల దగ్గర సాంకేతికంగా అద్భుతమైనటువంటి
మాంగళ్య రూపంలో చక్కగా ప్రత్యక్షమై అద్భుతమైనటువంటి తమ యొక్క ప్రభావవంతమైనటువంటి విశేషంతో కైంకర్యపురులు అందిస్తున్నటువంటి సేవలను స్వీకరిస్తున్నారు. చక్కని పొగడపూల దండను పరిమళభరితంగా తన యొక్క కంఠానికి ధరించినటువంటి ఆ వధువుగా ప్రకాశిస్తున్నటువంటి మాతృమూర్తి. అదిగో భగవానుడు కృష్ణుని యొక్క వక్షస్థలంలో నిరంతరం కాపురమున్నటువంటి ఆ చంద్రశోభ, చంద్రుని యొక్క కాంతులతో వెలిగేటువంటి అద్భుతమైన స్వరూపంతో అదిగో అనేక విధాలైనటువంటి పరిమళభరితమైన పుష్పాలతో కూర్చినటువంటి చక్కని గజపుష్పమాలాధారి అమ్మవారు ప్రకాశిస్తూ పొగడపూల పరిమళాలతో కూడినటువంటి చక్కని కళ్యాణ మండపంలో అందమైనటువంటి స్వరూపంతో అమ్మవారు ప్రకాశిస్తూ చక్కగా ఆ అద్భుతమైనటువంటి మాంగళ్య పూజా విశేషాన్ని స్వీకరిస్తూ ఉన్నారు. సంపత్యధిష్టాతృదేవ్యై మహాదేవ్యై నమో నమః. నమో వృద్ధిస్వరూపాయై వృద్ధిదాయై నమో నమః. సమస్తమైనటువంటి సంపదలకు అధిష్టాత ఆధారమైనటువంటి అధిష్టాతృస్వరూపమైనటువంటి మహాదేవి అమ్మా మీకు నమస్సుమాంజలులు. సమస్తమైనటువంటి కోరికలను అందించే విధంగా వృద్ధి, ఆ కోరికలలో వాళ్ళు కోరుతున్నటువంటి సమస్త పదార్థాలు వృద్ధిదాయకం అభివృద్ధిదాయకమైనటువంటి అంతా కూడా నీ స్వరూపంతో ప్రకాశిస్తుండగా వృద్ధిని కలిగిస్తూ అభివృద్ధిని చక్కగా జీవితంలో కలిగిస్తున్నటువంటి మీకు నమస్సుమాంజలు అని ప్రార్థిస్తూ అదిగో కైంకర్యపరులు అర్ఘ్యపాద్యాది విశేషాలతో అర్చనను సంపన్నం చేసి చక్కగా క్షీర విశేషాన్ని అమ్మవారికి నైవేద్యంగా ఇచ్చి చక్కని కాలానికి తగినటువంటి చూతఫలం మామిడి ఫలాలతో కూడినటువంటి నైవేద్యాన్ని అమ్మవారికి అందించారు. ఆ అద్భుతమైనటువంటి ఘృతం నేతితో తడిపిన కర్పూర నీరాజన విశేషాన్ని అందించి ఆ ఆనందాన్ని కలిగిస్తూ అదిగో మాంగళ్య ధారణ చేస్తున్నారు. పద్మావతీ రమణ గోవింద గో. జానదభిజానత సంకల్పమానం వికల్పమానముపకల్పమానముపకల్ప్తం ఘృతం తేజోవశీజ ఆయత్సంభూతం భూతం విద్యకేతుప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాథమగ్రస్తపన్నభితపన్న రోచదో రోచమాన శోభన శోభమాన కళ్యాణ.
मे तिस्रश्च मे तिस्रश्च मे पञ्चाच मे पञ्चाच मे सप्तच मे नवाच एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चादश च मे पञ्चादश च मे सप्तदश च मे सप्तदश च मे नवादश च मे नवादश च मे एकाविज्ञानदश त्रयोविज्ञानदश्च मे पञ्चाविज्ञानदश्च मे पञ्चाविज्ञानदश्च मे सप्तविज्ञानदश्च मे सप्तविज्ञानदश्च मे नवाविज्ञानदश्च मे नवाविज्ञानदश्च मे एकद्रग्गदच्छ मे एकद्रग्गदच्छ मे त्रयद्रग्गदच्छ मे ज्ञेना कल्पन्ताम् तदस्रश्च मे अष्टौ च मे द्वादश मे चोलादश मे विज्ञानदश्च मे चतुर्विज्ञानदश्च मे चतुर्विज्ञानदश्च मे अष्टाविज्ञानदश्च मे अष्टाविज्ञानदश्च मे द्वात्रग्गदच्छ मे द्वात्रग्गदच्छ मे षट्रग्गदच्छ मे षट्रग्गदच्छ मे चत्वारिज्ञानदच्च मे चत्वारिज्ञानदच्च मे चतुश्चत्वारिज्ञानदच्च मे चतुश्चत्वारिज्ञानदच्च मे अष्टाचत्वारिज्ञानदच्च मे ज्ञेना कल्पन्ताम् द्रविश्च मे द्रवे च मे दित्यवाच्च मे दित्यौहि च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवश्च मे त्रिवश्च च मे तुर्यवाच्च मे तुर्योहि च मे ज्ञेना कल्पन्ताम् अष्टवाच्च मे पष्टौहि च मोक्षा च मे वचा च मे ऋषभच्च मे वेगच्च मे रड्वाग्गश्च मे धेनुश्च मे ज्ञेना कल्पन्ताम् वाजाय स्वाहा प्रथवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा असावे स्वाहा हर्पदाय स्वाहा अन्ये मुद्दाय स्वाहा मुद्दाय वैनङ्गसिनाय स्वाहा विनङ्गसिना आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवानचपताय स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्ते रान्मित्राजायन्ता चियमानः ऊर्जे त्वाविष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाक्यज्ञेन कल्पतां मनो यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अस्यामेव प्रतिष्ठति कालाजनादिविद्महे बाहुदेवाय धीमहि तन्नो प्रचोदयात् महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు
వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ